देवोवाच देव देव महादेव त्रिकालज्ञमहेश्वर करुणाकर लीलेश पद्मानुग्रहकारक अशोक प्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं करुणाभक्तिमुक्तिकं राजरक्ष्यकरं दिव्यं तुर्यं परं दुर्लभं सर्वदेवानां सदुषशिखरास्पदं पद्मादीनां परागाणां नित्यदायकं समस्तदेव संसेव्यं महिमाद्यर्थसिद्धिदं श्रीमत्प्रभुरूपेण देवी प्रत्यक्षदायकं तव प्रीत्याख्यलक्ष्यामि समाहितमनाश्रमो अष्टोत्तरशताब्दस्य महालक्ष्मी सुदेवता क्लीं बीजं पदनिर्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्याससहितादिपरीतितः ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् आसाद्याम् अभयप्रदां मणिगणे नानाविधैर्भूषिताम् आकाभीषफलप्रदां हरिहरब्रह्मादिभिर्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते कमलधरां शुभगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूरिहरिप्रसीदमन्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां शरदां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विवाकरीं आदितिं सतीं नीतां वसुधां वसुधारिणीं नमामि कमलां मातां कामाक्षीं क्रोधसम्भवां अनुग्रहप्रदां भक्तिमनघां हरिवल्लभां अशोकामृतां गीतां लोकशोकविनाशिनीं विकरणनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्द्राणीन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं हृदिपुष्करिणीं शान्तां शुद्रमाल्यां परां श्रियं वात्सलेन्द्रियवर्णयां वरारोहां यशस्विनीं वसुन्धरां उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं सैन्यसौम्यां शुभप्रदां गृहवेशमदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुपक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वभवारिणीं नवदुर्गां महाकालीं ब्रह्म विष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं राशीकूलसहस्रदेवगणितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवप्रमेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर नमामि कमले कमलाय दाक्षी श्री विश्वमातर क्षीरोदरे कमलकोमलगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये विकालज्योतिर्विद्वान् संस्मासंविजितेन्द्रिय दारिद्र्य संकृत्वा सर्वमाप्नोति यत्नतः देवी नाम सहस्रे अष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मतरिकृतः मृदुवारेशतं लीमान् पठेत् वत्सरमात्रम् अष्टैश्वर्यम् अवाप्नोति कुबेरैव भूतले दारिद्र्यमोचनं नाम स्तोत्रम् अम्बापरं शतं येन श्रियमवाप्नोति दरिद्रकोटिजन्मसु भूत्वा मृत्युयुगानुभौकानस्य सायुज्यमाप्नुयात् कालकाले पडे नित्यं सर्वदुर्गोपशान्तिः